ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ವರ್ತತೆ. ಕಶ್ಯಪೋತ್ರಿರ್ಭರದ್ವಾಜಃ ವಿಶ್ವಾಮಿತ್ರೋಥ ಗೌತಮಃ ಜಮದಗ್ನಿರ್ವಸಿಷ್ಠಶ್ಚ ಸಪ್ತೈತೆ ಋಷಯಃ ಸ್ಮೃತಾಃ. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಃ ಏವಮಸ್ತಿ. ಕಶ್ಯಪಃ, ಅತ್ರಿಃ, ಭರದ್ವಾಜಃ, ವಿಶ್ವಾಮಿತ್ರಃ ಅಥ ಗೌತಮಃ, ಜಮದಗ್ನಿಃ, ವಸಿಷ್ಠಃ ಚ ಸಪ್ತ ಏತೆ ಋಷಯಃ ಸ್ಮೃತಾಃ. ಏತೆ ಸಪ್ತ ಋಷಯಃ ಸ್ಮೃತಾಃ. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಅನ್ವಯಂ ಪಶ್ಯಾಮಃ. ಕಶ್ಯಪಃ, ಅತ್ರಿಃ, ಭರದ್ವಾಜಃ, ವಿಶ್ವಾಮಿತ್ರಃ ಅಥ ಗೌತಮಃ, ಜಮದಗ್ನಿಃ, ವಸಿಷ್ಠಃ ಚ ಏತೆ ಸಪ್ತ ಋಷಯಃ ಸ್ಮೃತಾಃ. ವಯಂ ಋಷೀಣಾಂ ಪರಂಪರಾಯಾಂ ಸ್ಮಃ. अस्माकं या वैदिकी परंपरा वर्तते अस्यां परंपरायां वेदाः अत्यन्तपरमश्रेष्ठाः सन्ति. वेदानां द्रष्टारः ऋषयः. अतः यां वैदिकीं परंपरां वयम् अनुसरामः तत्र कारणीभूताः भवन्ति आद्याः ऋषयः. वयं ऋषिपरंपरायां स्मः. एतस्यां ऋषिपरंपरायां सप्त ऋषयः प्रसिद्धाः सन्ति. वयं तेषां ऋषीणां स्मरणं कुर्मः. अत्यन्त गौरवपूर्वकम् आदरपूर्वकं तेषां स्मरणं कुर्मः. अस्माकम् उत्तरदायित्वं सदापि स्मरामः. अतः एते सप्त ऋषयः भवन्ति. कश्यपः, अत्रिः, भरद्वाजः, विश्वामित्रः, गौतमः, जमदग्निः, वसिष्ठः चेति सप्त ऋषयः भवन्ति. एतेषां स्मरणं वयं पुनः पुनः कृत्वा वारं वारं कृत्वा तेषाम् उत्तरदायित्वं निर्वोढुं सिद्धाः भवामः. एते ऋषयः अस्माकं कृते महज्ञानं दत्तवन्तः. अतः कृतज्ञता भावनया तेषां स्मरणं कुर्मः. तैः यदुक्तं तद् वयं पालयामः. अन्येभ्यः जनेभ्यः वितरामः. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. पुनरेकवारं गायाम. कश्यपोत्रिर्भरद्वाजः विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः. एनं श्लोकं कण्ठपाठं कुर्वन्तु. अग्रिमं श्लोकं स्वीकृत्य पुनः आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.